अथ 10मोऽध्यायः। शौनक उवाच हत्वा स्वरिक्तस्पृधा ततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजैः प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमकारशीत्ततः। सूत उवाच वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तम् अथाच्युतोक्तम् प्रवृत्तविज्ञानविधूतविभ्रमः शशासगाम् इन्द्र इवाजिताश्रयः परिद्युपान्ताम् अनुजानुवर्तितः। कामं ववर्षपर्जन्यः सर्वकामदुगामही सिशिचुस्म व्रजान् गावः पयसोधस्वतीर्मुदा। नद्यः समुद्रागिरयः सवनस्पतिवीरुदः फलन्त्योषधयः सर्वाः काममन्वृतु तस्य वै। नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रौ अभवन् जन्तूनां राज्ञि करिहिचित्। उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरुरोहरथं कैश्चित् परिष्वक्तोऽभिवादितः। सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः। सत्सङ्गान् मुक्तदुस्सङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनम् तस्मिन्यस्तदियः पार्ताः सहेरन् विरहं कथम् दर्शनस्पर्शसंलाप शयनासनभोजनैः सर्वे ते अनिमिषैरक्षैः तमनुद्धृतचेतसः वीक्षन्तः स्नेहसम्बद्धा विचेलुः तत्र तत्रः व्यरुन्धन् उद्गलद्बाष्पम् औत्कण्ठ्याद्देवकीसुते निर्यात्यगारान्नो भद्रम् इति स्याद्बान्धवस्त्रियः। मृदङ्गशङ्खभेर्यश्च वीणापणवगोमुखाः दुन्धुर्यानकघण्टाद्या नेदुर्दुन्दुभयस्तताम् प्रासादशिखरारूढाः कुरुनार्योदिदृक्षया ववृषुः कुसुमैः कृष्णम् प्रेमव्रीडास्मितेक्षणाः। सितातपत्रम् जग्राह मुक्तादाम विभूषितम् रत्नदण्डम् गुडाकेशः प्रियः प्रियतमस्यः उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमै रेजे मधुपतिः पति अश्रूयन्ताशिषः सत्याः तत्र तत्र द्विजेरिदाः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसाम् कौरवेन्द्रपुरस्त्रीणाम् सर्वश्रुतिमनोहरः स वै किलायम् पुरुषः पुरातनो य एकासीदविशेषात्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशि सुप्तशक्तिषु स एव भूयो निजवीर्यचोदिताम् स्वजीवमायाम् प्रकृतिम् सृक्षतीम् अनामरूपात्मनि रूपनामनि विधित्समानो अनुससारशास्त्रकृत् स वायम् यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिष्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेषसत्त्वम् परिमार्ष्टुमर्हति स वायम् सख्यनुगीतसत्कथो
वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल दत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि ददद्युगे युगे अहो अलं श्लाघ्यतमं यदोःकुलम् अहो अलं पुण्यतमं मधोर्वनं यदेष पुंसां वृषभश्रियः पतिः स्वजन्मना च्रङ्क्रमणेन चाञ्चति अहो बत स्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेशितम् स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः सख्यधरामृतं मुहुः व्रजस्त्रियः सम्मुमुहुर्यदाशयाः या वीर्यशुल्केन हृदा स्वयंवरे प्रमत्य चैद्यप्रमुखान् हि शुष्मिणः प्रद्युम्न साम्बाम्बसुतादयो परा याश्चाहृता भौमवदे सहस्रशः एताः परं स्त्रीत्वम् अपास्तपेशलम् निरस्तशौचं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिः न जात्वपैत्या हृतिभिर्हृदि स्पृशन् एवं विदागदन्तीनां स गिरः पुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः पृतनां गोपीधाय मधुद्विषः परेभ्यः शङ्कितस्नेहात् प्रायुङ्क्तचतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विरहातुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभीरयोः परान् आनर्तान् भार्गवोपागात् श्रान्तबाहो मनाग्दिबुः तत्र तत्र तत्रत्यैः हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् गविष्टो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे दशमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।